सूर्यनारायणं वन्दे देवीं त्रिपुरसुन्दरी गुरूनधिगतार्थांश्च काम्यमपि कर्म त्रिविधं तत्र आरम्भणीयं केवलम् ऐहिकफलकम् आमुष्मिकफलकम् ऐहिकामुष्मिकफलकञ्च इति त्रिविधम् अस्ति। तत्र आद्यं किं केवलम् ऐहिकफलकम् आद्यं नाम त्रिविधम् इत्युक्तम् आद्यः प्रकारः स्वीकर्तव्यः। आद्यं नाम केवलैहिकफलकं काम्यकर्म कारीर्यादि कारीरी इष्टिः इति काचन इष्टिः वर्तते। इष्टिः यागः, इष्टिः नाम यागः इत्येव। वृष्ट्यर्थं वृष्टिः नाम वर्षा, तदर्थं क्रियमाणः अयं यागः कारीर्यादिकं। तत् ऐहिकं नाम इहलोके फलं ददाति। इदानीमेव फलम् अपेक्षितं चेत् केवल ऐहिकं पश्यतु। तत्तत् समयवर्ति शुष्यत् सस्य संजीवन हेतु वृष्टिकामिना क्रियते। तत् कारीरी इति कर्म ऐहिकफलकं कर्म तत् केन क्रियते? तत्तत् समयवर्ति शुष्यत् सस्य संजीवन हेतु वृष्टिकामिना पुरुषेण क्रियते। तस्य कोऽर्थः? तत्समयवर्ती तत्समये वर्तते इति तत्समयवर्ती। तत्समयवर्ती किं? तत्समयवर्ती शुष्यत् सस्यं। शुष्यत् सस्यम् इत्युक्तौ शुष्यत् नाम आर्द्रतारहितम् इत्यर्थः। सस्यं शुष्कं जायते, शुष्यद् वर्तते। शुष्यत् नाम शोषं प्राप्नुवद् वर्तते। इदानीं तत्र शोषणं प्राप्यमानं वर्तते। वृष्टिः नास्ति चेत् नष्टं भविष्यति इति शुष्यत् शत्रुप्रत्ययान्तशब्दः। गच्छन् इति उच्यते खलु। शोषणं न प्राप्तं किन्तु शुष्यद् वर्तते। अवगतं वा? किञ्चित् अंशेन शोषणं प्राप्तं, एवमेव त्यजामः चेत् पूर्णतया शुष्कं भविष्यति इति। तादृशं यत् सस्यं नाम क्षेत्रे वर्धते किल धान्यादिकं, तत् सस्यम् इति शब्देन उच्यते। किं सस्यं नाम ज्ञायते किल? न ज्ञायते वा? क्षेत्रे धान्यं सर्वम् आगच्छति किल, तत् सस्यम् इति शब्देन उच्यते। सस्यश्यामलां मातरं वन्दे इति उच्यते किल अस्माभिः। तत्र किमर्थं श्यामला वर्तते? अस्माकं भारतमाता सस्येन श्यामला, तदेव सस्यश्यामलां मातरं, तदेव सस्यं नाम क्षेत्रे वर्धते धान्यादिकं, तदेव हरितमयं श्यामलवर्णः तद्वशात् भवति भारतमातुः। अस्तु, शुष्यत् सस्य संजीवनं, सस्यानां संजीवनम् अपेक्षितं, न चेत् सस्यं नाशं प्राप्नोति। अवगतं वा? तादृशसञ्जीवनहेतु वृष्टिः भवति। सञ्जीवनहेतुः वृष्टिः भवति। वृष्टिरागच्छति चेत् सस्यानां सञ्जीवनं भवति, शुष्कता गच्छति। तादृशहेतु वृष्टि हेतुभूता या वृष्टिः, तादृशवृष्टौ कामनावान् यः सः वृष्टिकामी। वृष्टिकामी कीदृशवृष्टिकामी? शुष्यत् तत्समयवर्ति शुष्यत् सस्य संजीवन हेतु वृष्टिकामिना पुरुषेण कारीरिष्टिः क्रियते, न तु कालान्तरभावी वृष्टिकामेन अग्रिमवत्सरे मम वृष्टिः भवतु इति कश्चन इष्टिम् इदानीं न करोति। वृष्ट्यर्थम् इष्टिः क्रियते, यागः क्रियते, अग्रिमवर्षे वर्षः वृष्टिः भवतु इति वा? किं जातं? न दृश्यते। अस्तु, क्लेशो नास्ति, अत्र दृश्यते। कालान्तरे वृष्टिः भवतु इति वा, जन्मान्तरे अग्रिमजन्मनि मम वृष्टिः भवतु इति वा केनचित् पुरुषेण कारीरिष्टिः न क्रियते। इदानीन्तनकाले वृष्टिः अपेक्षिता इत्येव केचन कुर्वन्ति। अतः केवलम् ऐहिकफलकम्, इहलोके एव तस्य, इहलोकेपि इदानीमेव फलप्राप्तिः भवतु इति क्रियते इति ऐहिकफलकम्। केवल आमुष्मिकफलकं, केवलम् अमुष्मिन् लोके नाम अन्यः लोकः, तत्र मम भवतु फलम् इति एतदर्थं क्रियमाणः यागः स्वर्गाद्यर्थदर्शपूर्णमासादिकं। स्वर्गस्य इहलोकभोग्यत्वाभावात्, स्वर्गः इहलोके न अनुभवितुं शक्यते इति। ऐहिकामुष्मिकफल
ऐहिकामुष्मिकसाधारणफलकं यथा। तृतीयं वायव्यं श्वेतमालभेत भूतिकामः इति भूत्यादिफलकम् इत्यन्यत्र विस्तरः। भूतिः ऐश्वर्यं, वायव्यं श्वेतमालभेत वायुदेवताक श्वेतपशुद्रव्यकः कश्चन यागः विधीयते। भूतिः विभूतिर्भूति ऐश्वर्यम् इति अस्ति किल, ऐश्वर्यार्थं कश्चन यागः विधीयते। तत् तद्विषये अन्यत्र विस्तरः, नाम तद् इदानीं फलं न ददाति वा, एवं रीत्या विचारादिकम् अन्यत्र भवति। अत्र बहु विस्तारः कर्तुं न शक्यते इति त्यक्तवन्तः, अतः वयमपि त्यजामः। इतः परं ननु दर्शपूर्णमासादिकर्मणां व्रीह्यादिद्रव्याणाञ्च प्रत्यक्षेण लौकिकत्वात् कथं वेदस्य अलौकिकार्थबोधकत्वम् इति चेत् न इति शङ्कासमाधानरूपेण कश्चन नूतनः विषयः आरभ्यते। वेदः, वेदस्य कः उत्कर्षः? उत्कर्षः नाम श्रेष्ठता। वेदस्य का श्रेष्ठता? लोके यत् ज्ञातुं न शक्यते तत् वेदः बोधयति। अवगतं वा? इदानीम् अद्य आरम्भे मया किञ्चित् भाषणं क्रियमाणमस्ति। वेदः अस्मिन् लोके यत् ज्ञातुं न शक्यते तद्बोधनार्थं खलु वेदः प्रवृत्तः। अस्मिन् लोके यत् ज्ञातुं शक्यते तद् अस्मिन्नेव लोके ज्ञातुं शक्यते। ड्रोन् टेक्नालजि कृते वेदः अध्येतव्यः, तत् संस्कृतविषये मया उक्तम्। अस्तु, सः वेदः अवगन्तव्यश्चेत् शास्त्राणि अवगन्तव्यानि, शास्त्राणाम् अवगमार्थं संस्कृतविद्यायाः अपेक्षा अस्ति इति एवं रीत्या खलु जनाः लोके सर्वत्र सर्वस्मादपि प्रदेशात् संस्कृतं प्रति आगच्छन्ति इति। किमर्थम्? एतदर्थमेव अलौकिकः कश्चन विषयः ज्ञातव्यः, लौकिक एव कश्चन विषयः। सः महोदयः न कुप्यति, तस्य निकटे अयं प्रश्नः कृतः, समाधानम् उक्तं चेत् तदपि वदामि। अलौकिकः कश्चन विषयः ज्ञातव्यश्चेत् वेदे अस्ति इति सामान्यतः अस्ति। अत्र तु व्रीह्यादिद्रव्याणां प्रत्यक्ष व्रीह्यादिद्रव्याणि अधिकृत्य वेदः बोधयति, तत् प्रत्यक्षमेव खलु सर्वम् इति सामान्यतः कश्चन प्रश्नः। व्रीह्यादिद्रव्याणाञ्च दर्शपूर्णमासादिकर्मापि प्रत्यक्षं। कश्चन दर्शपूर्णमासप्रयोगम् अनुतिष्ठति इति चिन्तयामः, तस्य गृहं गम्यते चेत् सः दर्शपूर्णमासयागं कुर्वन् अस्ति इति न ज्ञायते वा? यागः प्रत्यक्षो वा न वा? प्रत्यक्ष एव, ज्ञातुं शक्यते इति। लौकिकत्वात् कथं वेदस्य अलौकिक अर्थबोधकत्वम्? अलौकिक अर्थबोधकत्वम् इति कथं? सर्वं लोके ज्ञायते किल, वेदेन ज्ञातव्यं वा इति चेत् न, एवं प्रश्नः न उचितः इत्यर्थः। कर्मणां प्रत्यक्षत्वेपि तेषां स्वर्गादिफलसाधनत्वम् अप्रत्यक्षम् इति तत्फलसाधनतया तत्कर्म कर्तव्यम् इत्येवं फलसाधनतया कर्मकर्तव्यताबोधकस्य वेदस्य अलौकिकार्थबोधकत्वात्। पश्यतु, कर्म प्रत्यक्षं, प्रयोगः प्रचलति, सोमयागः चलति इति वक्तुं शक्यते, किन्तु तस्य स्वर्गसाधनत्वं प्रत्यक्षं वा? स्वर्गनिरूपितसाधनत्वं, स्वर्गनिष्ठकार्यतानिरूपितकारणता यागे अस्ति किल, इयं कारणता प्रत्यक्षा वा? कपालगतकारणता प्रत्यक्षा वा इति भवान् प्रष्टुं शक्नोति। तन्तोः तन्तवः, कपालं त्यजामः, तन्तवः सन्ति, पटस्य कारणं। तन्तु प्रत्यक्षं यदा दृश्यते तदानीं तन्तुगतं पटकारणत्वं प्रत्यक्षं वा इत्यपि भवान् प्रष्टुं शक्नोति। इयं तन्तुरस्ति, तत्र दृश्यते वा न अस्तु, अस्य दर्शनेन, अस्य तन्तोः दर्शनेन पटकारणत्वं प्रत्यक्षमस्ति वा इति पुनः प्रष्टुं शक्यते। तदपि न प्रत्यक्षं किल, तथा न। तन्तुगतं पटसाधनत्वं, पटनिष्ठकार्यतानिरूपितकारणता तन्तुदर्शनकाले न ज्ञायते चेदपि अन्वयव्यतिरेकेण ज्ञातुं शक्यते। तन्तु उपयुज्यते चेत् पटः उत्पद्यते, तन्तूनाम् उपयोगः न क्रियते चेत् पटस्य उत्पत्तिः न जायते इति रीत्या अन्वयव्यतिरेकः प्रत्यक्षः। तेन प्रत्यक्षेण वयं कारणत्वं ज्ञातुं शक्नुमः, किन्तु यागे तदपि न। यागः क्रियते चेत् स्वर्गादिकं लभ्यते, यागादिकं धर्मः न क्रियते चेत् स्वर्गादिकं न लभ्यते इति अन्वयव्यतिरेकेपि अस्माकं गतिर्नास्ति वेदं त्यक्त्वा। अतः वचनेनैव ज्ञातव्यं वर्तते किं स्वर्गादिसाधनत्वं। तर्हि
स्वर्गसाधनत्वमेव खलु धर्मः। धर्मः नाम कः? वेदबोधित इष्टसाधनताको धर्मः इत्येव खलु उक्तं। वेद इष्टनिष्ठसाध्यता निरूपितसाधनता, साधनता एव धर्मः। वेदबोधित इष्टसाधनता कः? साधनता यत्र वर्तते सः धर्मः इति उच्यते। अवगतं वा? तर्हि धर्मत्वं वेदातिरिक्तप्रमाणेन ज्ञातुं न शक्यते इति अस्ति। तदेव अत्र उच्यते कर्मणां प्रत्यक्षत्वेपि तेषां स्वर्गादिफलसाधनत्वम् अप्रत्यक्षम् इति। तत्फलसाधनतया तत्कर्म कर्तव्यम्। एतत् फलसाधनतया इदं कर्म कर्तव्यम् इति कः जानाति? कश्चन दर्शपूर्णमासप्रयोगं करोति, कथं भवान् किमर्थं करोति इति प्रश्नं कुर्मः वयं तस्य निकटे। सः वदति स्वर्गार्थं करोमि। स्वर्गार्थम् अयं यागः कर्तव्यः इति भवान् कथं जानाति इति पृच्छामः चेत् सः वदति वेदेन ज्ञातवान्। किन्तु तन्तुवायस्य निकटे वस्त्रकारः कश्चन, तस्य निकटे वयं पृच्छामः एतद् उपयुज्यते चेत् पटनिर्माणं सम्भवति इति भवान् कथं जानाति? अहं जानामि, मम पिता कृतवान्, तदहं दृष्टवान् इत्येव वदति किल सः। अत्र तु तथा वक्तुं न शक्यते। यः याज्ञिकः तस्य पितापि याज्ञिकः भवेत्, किन्तु सः स्वर्गे तिष्ठति इति अयं कथं जानाति? न जानाति। सः स्वर्गेपि भवेत् अवश्यं। कुतः? सः पिता, तस्य पितापि याज्ञिकः, धार्मिकः, किन्तु स्वर्गे सः अस्ति इति कथम् अयं न जानाति। तत्फलसाधनतया तत्कर्म कर्तव्यम् इत्येवं फलसाधनतया कर्म कर्तव्यताबोधकस्य वेदस्य अलौकिक अर्थबोधकत्वात् एवं व्रीह्यादिद्रव्याणामपि अलौकिक अंशः वर्तते ज्ञातव्यः। पश्यतु, यागादिक्रियासाधनत्वं न प्रत्यक्षवेद्यं। यागक्रियायां व्रीहिः साधनम् इति प्रत्यक्षं न इत्युक्तौ यागे उपयुज्यते खलु, व्रीहि उपयुज्य खलु सः पुरोडाशं कृतवान् इति वक्तुं शक्यते। किन्तु अयं यागः व्रीह्याख्यद्रव्येण क्रियते चेत् यागः सम्पन्नो भवति, नो चेत् यागे वैगुण्यमस्ति इत्यादिकं वयं न जानीमः। कुतः? द्रव्यत्यागः खलु यागः। कञ्चन द्रव्यं स्वीकृत्य यागः कर्तुं शक्यते। माषं स्वीकृत्य पुरोडाशः निर्मातुं न शक्यते वा? अवश्यं शक्यते। माषाणामपि धान्यत्वमस्ति किल। माषः अपि धान्यमेव, किन्तु अमेध्या वै माषाः इति अस्ति वेदे। माषस्य यज्ञादिषु उपयोगः न क्रियते, लोके भोजनादिषु उपयोगः भवति। तत्र तादृशनिन्दा काचन वर्तते। माषस्य उपयोगः न कर्तव्यः इति निषेधः। इदं कथं ज्ञायते? कश्चन पुरोडाशार्थं व्रीहिं त्यक्त्वा अन्यत् किमपि स्वीकर्तुं शक्नोति। अतः व्रीह्यादिद्रव्याणामपि यागसाधनत्वेन रूपेण वेदेनैव ज्ञातुं शक्यते। फलसाधनतया कर्म एवं व्रीह्यादिद्रव्याणां यागादिक्रियासाधनत्वं न प्रत्यक्षवेद्यम् इति तद्बोधकस्यापि वेदवाक्यस्य अलौकिकार्थबोधकत्वम् इति न दोषः। इतः परं भावनाविषये विचारः भविष्यति। विधिवाक्यस्य विधायकत्वप्रकारः इतः परं कथ्यते। विधिवाक्यस्य विधायकत्वं कथम् इति इतः परं भविष्यति। तद् वयं श्वः पठामः। नूतनः विषयः तत्र किञ्चित् वक्तव्यमस्ति। आकाङ्क्षात्रयं सर्वमस्ति। भावनाविषये भवन्तः अपि ज्ञास्यन्ति किल। तत्र काञ्चीपुरे गच्छन्ति वा? तत्र तत्तद् शास्त्रे विद्यमानपारिभाषिकशब्दानां परिचयं कुर्वन्ति। मीमांसायां भावना इत्यादि कानिचन मुख्यानि तत्त्वानि सन्ति, तानि ज्ञातव्यानि। अत्र अयं विचारः आरभ्यते। भावनाविषये किञ्चित् निरूपणम् आरब्धं, तदारभ्य श्वः पठामः। मङ्गलश्लोकः। सूर्यनारायणं वन्दे देवी गुरूनधिगतार्थांश्च निरन्तरमहं भजे।